श्रीगुरुभ्यो नमः। श्री सत्यात्मतीर्थगुरुभ्यो नमः। अथ प्रथमोऽध्यायः। अर्जुन विषादयोगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुजुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मुं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महेश्वासा हेमार्जुनसमायुधे युयुधानो विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चेकितानः काशिराजश्च वीर्यवान् पुरुजित्कुन्तिभोजश्च शैब्यश्च दलपुङ्गवः युधांश्च विक्रान्तः कुन्तभोजश्च वीर्यवान् सौमध्यो द्रौपदेजाश्च सर्व एव महारथः। अस्माकं तु विशिष्टाय तान्निबोधद्विजोद्दम नायकाममसैन्यस्य संज्ञार्थं तान् ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च कृपश्चस्मिन्निञ्जयः अश्वत्थामामि कर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणा सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जनयन्नरचं गुरुवृद्धः पितामहः सिंहनादं विनोद्योच्चैः शङ्खं दध्नो प्रतापवान्। ततः शङ्खाश्च भेजश्च षडमानकगोमुखाः सहसैवाभ्यान्यन्त अशब्दस्तु मुलोऽभवत्। ततः श्वेतैर्हयैर्युक्ते महतिश्चिन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मतुः वाञ्छजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दध्नो महाशङ्खं भीमकन्मावृकोदरः अनन्दविजयं राजा कुन्ते पुत्रो युधिष्ठिरः नकुलस्सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेजाश्च सर्वजः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दध्नुः पृथक् पृथक् नघोषोधार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलोऽभ्यनुनादयन् अथ व्यवस्थितां दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्य शत्रुसंवादे धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यमिदमाहवहीपते। अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापितमेच्युत यावदेत्तान्निरीक्षेऽहं योत्सुकामानवस्थितान् चैन्मया सह योद्धव्यमस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहमेते त्रिसमागताः। धार्तराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रियचिकीर्षवः। सञ्जय उवाच एवमुक्त्वा ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोद्यमो भीष्मद्रोणप्रमुखतः सर्वेषां दमहेर्जिताम् उवाच पार्थपश्यैतां समवेतान् कुरूनिति तत्र पश्यत्स्थितान् पार्थः पितॄनुत पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा सुहृदान् सुकृतश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धूनवस्थितान् हृदयापरयाविष्टो विषीदन्निदमब्रवीत्। अर्जुन उवाच दृष्ट्वेवं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सेदन्त्यमगात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहरसश्च जायते गाण्डीवं सृंसते कस्तात् त्वक्चैव परिदक्ष्यते न च शक्नोम्यवस्थात् म्रमते वच मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोऽनुपश्यामि हत्वा स्वजनबाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितन्नो राज्यं भोगाः सुखानि च स किमेव स्थिता युद्धे प्राणान् त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुराः श्वशुराः पौत्राः शालाः सम्बन्धिनस्तदा एतान् न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किन्महे कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् त्वयि दानाददायिनः तस्मान्नाभावजं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् वचनं विगतं मत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति
योभोपहतचेत्सदः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं नग्नेजमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यत्फर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मादनादनाः हन्मे नट्टे कुलं कृष्णमधर्मोऽभिभावत्युत अधरमाविभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वा स्नेह जायते वर्णसङ्करः शङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषान्मुक्तपिण्डोदकक्रियाः दोषे रहितैः कुलघ्नानां वर्णसङ्करकारकैः उत्साचन्दे जातिधर्माः कुलधर्माश्च शाश्वताः उच्चन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रम अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राजसुखलोभेन हन्तुं समुद्यताः यदि मामप्रतीकारमशस्त्रं यत्रवाणयः भारतराष्ट्रारणे हन्युः तन्मे क्षयमधुरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उवाभिषत विसृज्य शशरं चापं शोकतं विघ्नमानसः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुन विषादयोगो नाम प्रथमोऽध्यायः।